ततो गृहदक्षिणपार्श्वे अधिदेवतास्थापनं पूजनं च कुर्यात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्भुवः स्वः ईश्वराय नमः। ईश्वरम् आवाहयामि स्थापयामि। ॐ श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरातरे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातम् ईषणनिखाडमुम् इखाड सर्वलोकम् इखाड। ॐ भूर्भुवः स्वः उमायै नमः। उमाम् आवाहयामि स्थापयामि। ॐ जदकरन्दः प्रथमं जायमान उदयन्त समुद्रादूतवा पुरीखात स्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं मये जातन्ते अर्बन्। ॐ भूर्भुवः स्वः स्कन्दाय नमः। स्कन्दम् आवाहयामि स्थापयामि। ॐ विषडोरराटमसि विषडोः स्वपत्रेस्थो विषडोः स्यूरोऽसि विषडोर्ध्रुवोऽसि वैषडवमसि विषडवे तव। ॐ भूर्भुवः स्वः विष्णवे नमः। विष्णुम् आवाहयामि स्थापयामि। ॐ आब्रह्मण ब्राह्मणो ब्रह्मवर्चसि जायतामाराष्ट्रे राजन्यः सूर इखव्योतिव्याधिमहारथो जायतान्दुग्धरीधेनुर्बोढान्नडवानासुः सप्ते पुरन्धिर्जोखा जिषुरथेष्ठा शोभेयो जुवास्य जजमानस्य वीरो जायतान्निकामेनिकामेनः पर्जन्यो बरेखदफलवतयो न ओखधयः पचयन्तान् योगक्षेमो नः कल्पताम्। ॐ भूर्भुवः स्वः ब्रह्मणे नमः। ब्रह्माणम् आवाहयामि स्थापयामि। ॐ सजोखा इन्द्रसगणो मरुद्भिः सोमं पिब पितरः शूरविद्वान् जहि शतरु रपमृदो नुदसवाथा भयं क्रीडुहि विषवतो नः। ॐ भूर्भुवः स्वः इन्द्राय नमः। इन्द्रम् आवाहयामि स्थापयामि। ॐ जमायतवाङ्गीरशवते पितरिमते स्वाहा स्वाहा घर्माय स्वाहा घर्मः पितरे। ॐ भूर्भुवः स्वः यमाय नमः। यमाम् आवाहयामि स्थापयामि। ॐ करे क्षीरोऽसि समुद्रस्य तवाञ्छितया उन्नयामि समापो अद्भिरगमत समुखदिभिरोखदिः। ॐ भूर्भुवः स्वः कालाय नमः। कालम् आवाहयामि स्थापयामि। ॐ चितरा वसो स्वस्ति ते पारमसीय। ॐ भूर्भुवः स्वः चित्रगुप्ताय नमः। चित्रगुप्तम् आवाहयामि स्थापयामि। दक्षिणहस्ते अक्षतान् गृहीत्वा ॐ मानो ज्योतिर्जुखतामाजस्य बृहस्पतिर्जग्न्यमेमन्तनो त्वरिष्टान् जग्न्यगुं समेमन्दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठा।